मुनित्रयं नमस्कृत्य दुत्तीः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। श्रौत्रार्हन्ति च निर्गुण्यैर्महर्षिभिर्हरदिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरां। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य लिङ्गानुशासनम् इत्याख्यं प्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र तृतीयः पाठः गतपाठः प्रवृत्तः। अस्मिन् तृतीये पाठे तावत् आदौ स्त्र्यधिकारस्य अथवा स्त्रीलिङ्गाधिकारस्य सूत्राणि पठितानि। तत्र षड्विंशं सूत्रं षष्कुलिराजिकुट्यशनिवर्तिभ्रुकुटित्रुटिवलिपङ्क्तयः इति सूत्रं पठितम्। एते स्त्रियान् स्युः इयं षष्कुलिः इत्यादयः तत्र प्रयोगाः पठिताः। ततः प्रतिपदापद्विपत्सम्पच्छरत्संसत्परिषत् उषः संवित् क्षुत् पुन्मुत्समिधः इति अग्रिमं सूत्रं पठितम्। अत्र प्रतिपद् इत्यादयः एते शब्दाः स्त्रीलिङ्गे भवति इति लिङ्गानुशासनं कृतम्। इयं प्रतिपत् उषा उच्छन्ति, उषाः प्रातरधिष्ठात्री देवता, अपि च अन्यानि अपि रूपाणि अत्र दृष्टानि। तत्र सामान्यतया प्रकृतिप्रत्ययविभागः अपि चिन्तितः। तदनन्तरम् आशीर्धूः पूर्गीर्द्वारः इति अग्रिमं सूत्रं पठितं। नाम अत्र आशीः, धूः, पूः, गीः, द्वाः एते शब्दाः स्त्रीलिङ्गे भवन्ति। इयमाशीः इत्यादिः एवम् इत्यत्र प्रयोगाः भवन्ति, स्त्रीलिङ्गे इमे भवन्ति तदुक्तम्। ततः सूत्रं पठितम् अप्सुमनः समासिकतावर्षाणां बहुत्वं च इति। अस्य तत्र नाम शब्दाः अत्र ये पठिताः, अप् इति शब्दः, सुमनस्, समासिकता, वर्षा एते शब्दाः स्त्रीलिङ्गे, नित्यस्त्रीलिङ्गे बहुत्वे बहुवचने च भवन्ति इति पठितम्। अबादिनां पञ्चानां स्त्रीत्वं स्यात् बहुत्वं च। आप इमाः स्त्रियः सुमनसः पुष्पं, सुमना मालती जातिः, देववाची तु पुंस्येव, सुपर्वाणः सुमनसः, बहुत्वं प्रायिकम्, एका च सिकता तैलदाने असमर्था इत्यर्थगतसूत्रे भाष्यप्रयोगात्। समान् समां विजायते इत्यत्र समायान् समायाम् इति भाष्याच्च। विभाषाघ्राधेट् इति सूत्रे अघ्रासातान् सुमनसौ इति वृत्तिव्याख्यायां हरदत्तोऽप्येवम्। नाम तत्र बहुत्वमपि दृश्यते, द्वित्वम् एकत्वं चापि दृश्यते, बहुत्वं द्विदं प्रायिकम् इत्युक्तं। तदनन्तरं सूत्रं पठितं स्रक्त्वग्ज्योग्वाग्यवागुनौ स्फिजः। इयं स्रक्, इयं त्वक्, इयं ज्योक्, इयं वाक्, इयं व्यवागुः, इयं नौः, इयं स्फिक् इति इमानि उदाहरणानि अत्र दृष्टानि। स्त्रीलिङ्गे एतानि भवन्ति इति दृष्टं। ततः त्रिटिसीमासम्बद्ध्याः इति अग्रिमं सूत्रं पठितं। त्रिटिः सीमासम्बद्ध्या एते शब्दाः स्त्रीलिङ्गे भवन्ति इति सूत्रस्य अर्थः दृष्टः। ततः चुल्लिवेणिखार्यश्च, चुल्लिशब्दः, वेणिशब्दः, खारीशब्दश्च स्त्रीलिङ्गे भवति इति स्पष्टम् इत्युक्तं मूले। ततः ताराधारा ज्योत्सनादयश्च इति अग्रिमं सूत्रं पठितं। ताराधारा ज्योत्सनादयः नाम इत्यादयः शब्दाः एते स्त्रीलिङ्गे भवन्ति। अन्ते उक्तं स्त्र्यधिकारे शलाका स्त्रियान् नित्यं, शलाका इति शब्दः स्त्रीलिङ्गे भवति, नित्यं नित्यस्त्रीलिङ्गे भवति। तर्हि नाम पूर्वमेव तत्र स्त्री इति अधिकारः कृतः एव वर्तते, अतः नित्यता एव खलु भवति इति कृत्वा पुनरपि नित्यग्रहणम् अत्र कथयति। यत् पूर्वेषां नाम प्राक्तनसूत्राणाम् अत्र लिङ्गविधानं नित्यं नास्ति, क्वचित् लिङ्गान्तरमपि भवितुम् अर्हति इति स्त्र्यधिकारः अथवा स्त्रीलिङ्गाधिकारः अस्माभिः पठितः। ततः अनन्तरं पुंलिङ्गाधिकारः अपि आरब्धः। पुल्लिङ्गाधिकारस्य
पुल्लिङ्गाधिकार एवं पुल्लिङ्गाधिकारस्य तत्र आरम्भः जातः। पुल्लिङ्गाधिकारस्य तु अवान्तरः एषः प्रथमः पाठः आरब्धः, यद्यपि आहत्य अस्मत्क्रमे तु तृतीयः लिङ्गानुशासनस्य अयं पाठः। सम्यक्। तत्रैव अवान्तरः अयं पाठः पुल्लिङ्गाधिकारस्थः आरब्धः। तत्र आदौ सूत्रं पठितं पुमान्, तत्र उक्तम् अधिकारोऽयम्, अयम् अधिकारः वर्तते। ततः घञबन्तः इति अग्रिमं सूत्रं पठितं। नाम घञ् प्रत्ययान्ताः अप्रत्ययान्ताश्च तत्र पुल्लिङ्गे भवन्ति इति सूत्रस्य अर्थः दृष्टः। पाकः, त्यागः, करः, गरः, इमानि उदाहरणानि अत्र दृष्टानि। भावार्थ एव इदं नपुंसकत्वविशिष्टे भावे तल्युड्भ्यां स्त्रीत्वविशिष्टे तु क्तिन्नादिभिः बाधेन परिशेषात् कर्मादौ तु घञाद्यन्तमपि विशेष्यलिङ्गं तथा च भाष्यं सम्बन्धम् अनुवर्तिष्यते इति। नाम प्रयोगसहितम् अत्र दर्शितं। नाम कथं भावार्थ एव अत्र कुतः लभ्यते इति चर्चितं। ततः सूत्रं पठितं घाजन्तश्च इति। तर्हि तत्र घप्रत्ययान्ताः अचप्रत्ययान्ताश्च ये शब्दाः भवन्ति तेऽपि पुल्लिङ्गे एव भवन्ति इति सूत्रस्य अर्थः दृष्टः। विस्तरः, गोचरः, चयः, जयः, इमानि उदाहरणानि दृष्टानि। ततः भयलिङ्गभगपदानि नपुंसके इति अग्रिमं सूत्रं पठितम्। एतानि भयादीनि शब्दानि शब्दस्वरूपाणि नपुंसकलिङ्गे भवन्ति। भयं लिङ्गं, भगं पदम्, इमानि उदाहरणानि अत्र दृष्टानि। ततः सूत्रं पठितं नङन्तः, नङ् प्रत्ययान्तः पुंसि स्यात् इति तस्य अर्थः दृष्टः। यज्ञः, यत्नः इति तत्र नङ् प्रत्ययान्तस्य उदाहरणद्वयमिदं दृष्टं। पुंसि पुल्लिङ्गविधानं च सूत्रेण कृतं। ततः याच्ञा स्त्रियां पूर्वस्यापवादः नङ् तत्त्वम् अस्ति चेदपि अत्र स्त्रीलिङ्गत्वं भवति इति भावः। ततः क्यन्तो घ्युः इति सूत्रं पठितं। किप्रत्ययान्तः घुः पुंसि स्यात् आधिः, निधिः, उदधिः इति एते प्रयोगाः पुंसि दृष्टाः किप्रत्ययान्ताः। क्यन्तः किं दानम्, अत्र घुसंज्ञकः धातुः अस्ति परन्तु किप्रत्ययः नास्ति, ल्युड् अस्ति। घुः किं जज्ञिर्बीजं, सम्यक् जज्ञिः इति प्रयोगश्च तत्र दृष्टः, साधितः। ततः इषुधिः स्त्री च इति अग्रिमं सूत्रं पठितम्। इषुधिशब्दः स्त्रियां पुंसि च पूर्वस्यापवादः। नाम स्त्रीलिङ्गे भवति, पुल्लिङ्गे अपि भवति। पूर्वसूत्रस्य अयम् अपवादो भवति इति भावः। सम्यक्। ततः सूत्रं पठितं देवासुरात्मस्वर्गगिरिसमुद्रनखकेशदन्तस्तनभुजकण्ठखड्गशरपङ्काभिधानानि इति। नाम देवादिशब्दविधानशब्दाः अथवा देवादिवाचकाः ये शब्दाः वर्तन्ते ते शब्दाः अपि पुंसि भवन्ति। देवादयः तु भवन्त्येव इति। एतानि पुंसि स्युः इत्युक्तं। देवाः, असुराः दैत्याः, आत्मा क्षेत्रज्ञः, स्वर्गो नाकः, गिरिः पर्वतः, समुद्रोऽब्धिः, नखः कररुहः, केशः शिरोरुहः, दन्तो दशनः, स्तनः कुचः, भुजोदोः, कण्ठो गलः, खड्गः करवालः, शरो मार्गणः, पङ्कः कर्दमः इत्यादि इमानि अत्र उदाहरणानि भवन्ति इति सविस्तरं तत्र अस्माभिः पठितं, विचारितम्। एवञ्च एतावान् विशेषः अस्माभिः गते सूत्रे पठितः। गतसूत्रस्य अन्ते व्याख्यापङ्क्तयः इत्थमासन्। तत्र भयलिङ्गेत्यादि पूर्वस्यापवादोऽयं क्यन्तो घुः किप्रत्ययोऽन्तः परो यस्मात् तादृशो घुसंज्ञको धातुस्तद्घटितः पुमान् इत्यर्थः। देवासुर अत्र पङ्कशब्दान्तद्वन्द्वं कृत्वा तस्य षष्ठीसमासो विधानशब्देन कर्तव्यः। अविधानशब्दः करणलुडन्तः वाचकशब्दपरः, तेन देवादिशब्दवाच्यतावच्छेदकेत्यादिपूर्ववद्बोध्यं शब्दस्वरूपापेक्षया च नपुंसकत्वम् इति तत्र एतावत्पर्यन्तं व्याख्याभागञ्च वयं पठितवन्तः। अयं तृतीयः पाठः लिङ्गानुशासनप्रकरणस्य अस्माकं क्रमे प्रवृत्तः। किञ्च स्त्र्यधिकारस्य तृतीयः अवान्तरः पाठः, पुल्लिङ्गाधिकारस्य च प्रथमः
अवान्तरः पाठः अपि अत्र सम्पन्नः दृष्टः। अधुना लिङ्गानुशासनप्रकरणस्य अस्माकं क्रमे चतुर्थः पाठः तत्र आरब्धः भवति। अग्रिमं सूत्रं भवति। अग्रिमसूत्रं प्रति व्याख्याता तत्र इङ्गितं करोति। त्रिविष्टिप नैव त्रिविष्टप इत्युक्त्वा तदिदं सूत्रं पठामः। मूले पश्यामः। त्रिविष्टपत्त्रिभुवने नपुंसके इत्यस्ति, एवं खलु। त्रिविष्टपञ्च त्रिभुवनञ्च त्रिविष्टपत्त्रिभुवने, एवं खलु। इति प्रथमाविभक्तेः द्विवचनान्तम् इदं भवति। नपुंसके इति सप्तमीविभक्तेः एकवचनान्तम् इदं पदं भवति। सम्यक्। ततः प्रकृते लिङ्गम् इति अनुवर्तते, पुमान् इति तु नानुवर्तते। अनुवर्तते चेदपि नपुंसके इति पदग्रहण सामर्थ्यात् तस्य बाधो भवति। तत्र मूले उक्तं स्पष्टं नाम स्पष्टम् अस्ति, इतः अग्रे किमपि वक्तव्यं नास्ति, सूत्रार्थः स्पष्टः एव अस्ति। त्रिविष्टपञ्च त्रिभुवनञ्च त्रिविष्टपत्त्रिभुवने, एतत् शब्दद्वयमपि नपुंसकलिङ्गे भवति। तृतीयं विष्टपं त्रिविष्टपम् इति उक्तवान्, नाम तस्य विग्रहः उक्तः मूले। स्वर्गाभिधानतया पुंस्त्वे प्राप्ते अयमारम्भः। तत्र किमुक्तं, स्वर्गाभिधानतया पुंस्त्वे प्राप्ते अयमारम्भः। तत्र स्वर्गशब्दः देवासुरात्मस्वर्ग इत्यत्र स्वर्गशब्दः पठितः, तद्वाचकः अयं शब्दः इति कृत्वा पुल्लिङ्गता प्राप्ता इति कृत्वा तस्य अयम् अपवादः अत्र पठितः, अतः नपुंसकलिङ्गे भवति। तृतीयं विष्टं त्रिविष्टपम् इति अस्ति। नाम तृतीयं विष्टपम् अर्थात् भूतलं, तत् त्रिविष्टपम् इत्युच्यते। सम्यक्। इदं त्रिविष्टपम्, इदं त्रिभुवनम् इत्यपि अत्र उदाहरणम् अवगन्तव्यम्। ततः व्याख्याता किं कथयति? स्वर्गाभिधानत्वात् पुंस्त्वे प्राप्ते अयमारम्भः। अत एवाहामरसिंहः, अत एवेह इति स्यात् वा इति। अत एव आह अमरसिंहः क्लीबे त्रिविष्टपम् इति। अतः सर्वम् एतत् पाणिनिम् अवलोक्य एव कोशेऽपि व्यवस्थां कृतवान् क्वचित् इति एषः कथयति। नाम अत एव सः एवं कथयति इति। सम्यक्। एतावान् विशेषः अस्मिन् सूत्रे भवति। अधुना अग्रिमं सूत्रं वयं पठामः। अग्रिमं सूत्रं भवति तत्र द्यौः स्त्रियाम् इति। सम्यक्। तत्र द्यौः इति प्रथमाविभक्तेः एकवचनान्तं भवति। स्त्रियाम् इति सप्तमीविभक्तेः एकवचनान्तं भवति। लिङ्गम् इति अनुवर्तते, पुमान् इति तु न सम्बद्धं भवति पदं, यतः स्त्रियाम् इति उक्तं वर्तते। सम्यक्। तत्र मूले नाम सूत्रस्य अर्थः कः? नाम तत्र वस्तुतः अर्थावगमनाय आदौ तत्र नाम मूले यद्वचनमस्ति तदपि पठनीयं। द्योदिवोस्तन्त्रेण उपादानमिदम्। नाम एकः द्यो इति शब्दः भवति, अपरः दिवशब्दः इति भवति। द्वयोः अपि अत्र ग्रहणं भवति। द्यो दिवोः तन्त्रेण उपादानमिदं। तन्त्रं नाम तदेव अत्र सूत्रैः कथम् अत्र तन्त्रं भवति, नाम उभयोः कथं रूपं समानमेव लभ्यते चेत् द्यो इति यः शब्दः, तस्मात् गोतोणिति इत्यनेन सर्वनामस्थानविभक्तिः या भवति तस्य अणितोद्भावः क्रियते, अचोन्यणिति इत्यनेन वृद्धिः भवति। सु इत्यस्य ऋत्वादिकं कृत्वा द्यौः इति सिद्धं भवति। ततः दिव इत्यस्मात् सुप्रत्ययः कृते दिव औत् इत्यनेन औदादेशे सत्यपि द्यौ इति शब्दः सिद्धः भवति, विभक्तित्वे परतः द्यौः इति सिद्ध्यति। एवं खलु। अतः तन्त्रेण नाम एतादृशतन्त्रं यदा पश्यामः, इतोपि मूले अत्र यदा गच्छामः तर्हि द्योतिशब्दात् दिव् इति शब्दात् च शब्दद्वयादपि प्रकृते द्यौः इति शब्दः सिद्धः भवति। सम्यक्। अतः उभाभ्यां निष्पन्नः यः द्यौ इति शब्दः प्रकृते तस्य तत्र
स्त्रीलिङ्गता भवति इति अत्र इदं वक्तुम् इष्यमाणम् अस्ति ग्रन्थकारेण। सम्यक्। वस्तुतः मूलतः तु शब्दः अत्र द्यौ इति शब्दः दिव् इति शब्दः, अनयोः द्वयोः स्त्रीत्वं वक्तव्यं। द्यौः इति तु निष्पन्नं पदं भवति वृद्ध्यादिकं विधाय विभक्तिकार्यं च कृत्वा इति भावः। इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अधुना वयं तत्र अग्रिमं सूत्रं पठामः। अग्रिमसूत्रं प्रति व्याख्याता इङ्गितं करोति इषुबाहू। मूले पश्यामश्चेत् इषुबाहू स्त्रियाञ्च इति दृश्यते सूत्रं। सम्यक्। तत्र इषुश्च बाहुश्च इषुबाहू इति प्रथमाविभक्तेः द्विवचनान्तं पदं भवति। स्त्रियाम् इति सप्तमीविभक्तेः एकवचनान्तं भवति। च इति अव्ययं भवति। पुमान् इति अनुवर्तते, लिङ्गम् इति च अनुवर्तते। तत्र उच्यते मूले चात् पुंसि नाम चकारात् तत्र पुल्लिङ्गता अपि गृह्यते। अतः इषुः, इयम् इषुः, एष इषुः, इयं बाहुः, एष बाहुः इति उभयथापि प्रयोगः भवति। सम्यक्। तत्र व्याख्याता किं कथयन्नस्ति इत्यपि सकृत् पश्यामः। शरभुजपर्याया विमौ, इषुशब्दः शरपर्यायः, बाहुशब्दस्तु भुजपर्यायः इति भावः। सम्यक्। इति अयम् एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रम् अधुना पश्यामः। व्याख्याता इङ्गितं करोति अग्रिमसूत्रं प्रति बाणकाण्डौ। मूले पश्यामश्चेत् बाणकाण्डौ नपुंसके च इति दृश्यते सूत्रं। सम्यक्। बाणश्च काण्डश्च बाणकाण्डौ इतरेतरयोगद्वन्द्वः भवति। नपुंसके इति सप्तमी विभक्तेः एकवचनान्तं भवति। च इति अव्ययपदं भवति। सम्यक्। तत्र अत्रापि उच्यमानं वर्तते चात् पुंसि नाम पुंलिङ्गे अपि भवतः बाणकाण्डौ शब्दः, नपुंसके तु भवत एव इति भावः। सम्यक्। तत्र मूले उच्यते त्रिविष्टपेत्यादिचतुस्सूत्री देवासुरेत्यस्यापवादः। अस्तु, ततः पूर्वं अत्र उदाहरणद्वयं खलु सम्पन्नम्। अयं बाणः, इदं बाणम्, अयं काण्डः, इदं काण्डम्, एवम् अत्र शब्दप्रयोगः द्रष्टव्यः। बाणकाण्डौ नपुंसके च इत्यत्र नाम लिङ्गव्यवस्था एवं द्रष्टव्या। न किमुक्तं तत्र त्रिविष्टपेत्यादिचतुस्सूत्री देवासुरेत्यस्यापवादः। त्रिविष्टपेत्य इत्यतः पूर्वं सूत्रं पठितं खलु अस्माभिः, देवासुरात्म इत्यादि, तस्य सूत्रस्य अयम् अपवादः भवति इति भावः। सम्यक्। तेन अत्र प्राप्तं, अत्र पुल्लिङ्गता नित्यं क्वचित् प्राप्ता भवति, अथवा पुल्लिङ्गता प्राप्ता भवति, तस्याः बाधः क्रियते इति भावः। ततः व्याख्याता कथयति बाणकाण्डौ शराभिधानोऽयं, शर इत्येतस्य अभिधानवाचकत्वं भजेते एतौ शब्दौ। अतः अत्र अयम् अपवादः नपुंसकत्वाय आरभ्यते। वस्तु नपुंसकत्वाय आरभ्यते, तर्हि नपुंसकत्वम् अपि भवति, पुंस्त्वम् अपि भवति इति भावः। सम्यक्। तदनन्तरम् अत्र अस्मिन् सूत्रे तु एतावानेव विशेषः भवति। अग्रिमं सूत्रं पठामः। नान्त इति कथयति। मूले सूत्रं पश्यामश्चेत् सूत्रं भवति नान्तः। सम्यक्। तत्र न अन्ते यस्य सः नान्तः बहुव्रीहिः भवति। मूले कथयति अयं पुंसि, यतः पुमान् इति अधिकारः लभ्यते खलु, पुनश्च लिङ्गम् इत्यपि अधिकारः लभ्यते, अतः एवमुच्यते अयं पुंसि नाम अयं शब्दः पुल्लिङ्गे भवति इति। कः नान्तः? नान्ते यस्य सः नान्तः। तर्हि तत्र उच्यते
व्याख्याता कथयन् नान्तप्रत्ययान्त इत्यर्थः। राजा तक्षा, राजा इत्यत्र कः मूलशब्दः? राजन्। तक्षा इत्यत्र कः मूलशब्दः? तक्षन् इति अस्ति। राजन् इति शब्दात् कनिन् प्रत्यये सति राजन् इति राज इति धातोः कनिन् प्रत्यये राजन् इति सिद्ध्यति। तक्षधातोः कनिन् प्रत्यये तक्षन् इति सिद्ध्यति इत्यस्ति। अग्रे किमुच्यते? न च चर्मवर्मादिषु अतिव्याप्तिः, तथा चेत् चर्मन् वर्मन् इत्यादयः अपि पुंसि स्युः। एवं खलु? कुतः कथयति? मन्द्यच्को कर्तरि इति नपुंसकप्रकरणे वक्ष्यमाणत्वात्। नाम नपुंसकप्रकरणे तत्र चर्मन् वर्मन् इत्यादीनां नपुंसकत्वविधानम् अग्रे वक्ष्यते। अतः उत्सर्गापवादव्यवस्था तत्र दृष्ट्वा एव निर्णयः कर्तव्यः। यः कः नकारान्तः पुल्लिङ्गे भवति, कः नकारान्तः पुल्लिङ्गे च न भवति इति भावः। सम्यक्। अग्रिमं सूत्रं व्याख्याता त्यक्तवान् अस्ति। वयम् अग्रिमं सूत्रं पठामः। तत्र मूले सूत्रं दृश्यते। क्रतुपुरुषकपोलगुल्फमेधा, पुनः वदामि, क्रतुपुष्पकपोलगुल्फमेघाभिधानानि इति भवति अग्रिमं सूत्रम्। एवञ्च तदेव अत्र विग्रहः द्रष्टव्यः। नाम क्रतुपुरुषकपोलगुल्फमेघ एतेषाम् इतरेतरयोगद्वन्द्वः भवति। क्रतुपुरुषकपोलगुल्फमेघाः ये सन्ति तेषाम् अभिधानानि क्रतुपुष्पकपोलगुल्फमेघाभिधानानि। प्रथमविभक्तेः बहुवचनान्तमिदं पदं भवति। पुमान् इति अनुवर्तते, लिङ्गम् इति च अनुवर्तते। सम्यक्। तर्हि कः अर्थः इति चेत् क्रतु पुरुष कपोल गुल्फ मेघ एतद्वाचकाः ये शब्दाः सन्ति ते शब्दाः पुल्लिङ्गे भवन्ति इति भावः। सम्यक्। तर्हि तत्र वयं अत्र उदाहरणानि पश्यामः। तत्र मूले कथयति क्रतुरध्वरः, क्रतुः अध्वरः भवति इति। नाम यज्ञः, तस्य अन्येपि शब्दाः वर्तन्ते। सवः, अध्वरः, यागः, सप्ततन्तु, मखः, क्रतुः। एवं खलु? पुरुषो नरः, कपोलो गण्डः, गुल्फः प्रपदः, मेघो नीरदः। अतः अत्र अध्वरनरगण्डप्रपदनीरदादयः शब्दाः अपि पुल्लिङ्गे भवन्ति। यतोहि क्रत्वादिवाचकाः इमे वर्तन्ते, अतः कारणात्। समीचीनम्। इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रं प्रति व्याख्याता इङ्गितं करोति। पठन्नेव अस्ति सूत्रम्। अभ्रं नपुंसकमिति मूले पश्यामश्चेत् अभ्रं नपुंसकम् इति भवति सूत्रं। तत्र अभ्रम् इति प्रथमाविभक्तेः एकवचनान्तं पदं भवति। नपुंसकम् इति अपि प्रथमाविभक्तेः एकवचनान्तमेव भवति। तत्र एवं लिङ्गम् इति अनुवर्तते। पुमान् इति तु नपुंसकग्रहणेन प्रकृते बाध्यते। पूर्वस्यापवादः इति उच्यते। मेघवाचकः भवति खलु? अतः प्राक्तनेन पुंस्त्वं प्राप्तं प्रकृतसूत्रेण तत्र नपुंसकत्वम् उच्यते। सम्यक्। अतः अभ्रम् इति भवति। व्याख्याता कथयति मेघाविधानविषये पूर्वस्यापवादः इत्यर्थः। पूर्वस्य अयमपवादो भवति इति भावः। सम्यक्। इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रम् अधुना पठामः। तत्र सूत्रं भवति एवम्। उकारान्तः इति। तत्र उकारः अन्ते यस्य सः उकारान्तः, अत्र बहुव्रीहिः भवति। पुमान् इति अधिकारः प्रकृते सम्बध्यते। समीचीनम्। तर्हि कः शब्दः? उकारान्तशब्दः
पुल्लिङ्गे भवति। अयं पुंसि स्यात् इत्युक्तं खलु। प्रभुः, इक्षुः इति शब्दः अस्ति खलु। अतः प्रकृते अत्र पुल्लिङ्गता ज्ञेया उकारान्तः इत्यनेन। अग्रे अत्र उच्यते नाम किं सर्वेपि शब्दाः उकारान्ताः पुल्लिङ्गस्थाः एव भवन्ति वा इति चेत् तथा न। अतः तदर्थम् अग्रे कथयति हनुर्हट्टविलासिन्यां नृत्यारम्भे गदे स्त्रियां द्वयोः कपोलावयवे इति मेदिनी इत्युच्यते। नाम हनु इति कश्चन शब्दः वर्तते। सः विलासिन्यां नाम विलासिन्यार्थे नृत्यारम्भार्थे च एवं खलु। अपि च गदार्थे च स्त्रीलिङ्गे भवति। कः हनु इति शब्दः उकारान्तः अस्ति चेत् एवं खलु। द्वयोः कपोलावयवः इति मन्ये इति मेदिनी। मेदिनी कोशे एतद्लिखितमस्ति नाम कपोलावयवार्थे तु स्त्रीलिङ्गता अपि भवति पुल्लिङ्गता अपि भवति इति भावः। पुनश्च करेणुः इति शब्दः यः अस्ति सः इभि हस्तिनी भवति खलु। तस्याः कृते उच्यते। तस्मिन् अर्थे करेणु इति शब्दः स्त्रीलिङ्गे भवति। सम्यक्। नेभे इत्यमरः इभार्थे नाम यः गजः वर्तते पुल्लिङ्गे तस्मिन् अर्थे तु स्त्रीलिङ्गे न भवति। कः करेणु शब्दः परन्तु इभ्यां तत्र हस्तिनी या भवति तस्याः अर्थे तु स्त्रीलिङ्गे भवति इति अमरः नाम इति एवम् अमरकोशे उक्तं वर्तते। तर्हि उकारान्ताः एते शब्दाः भिन्नलिङ्गेषु दृश्यन्ते खलु इति चेत् उच्यते एवं जातीयकविशेषवचनाक्रान्तस्तु प्रकृतसूत्रस्य विषयः। नाम एवं जातीयकविशेषवचन अनाक्रान्तस्तु प्रकृतसूत्रस्य विषयः एवं भवति। नाम एतादृशाः एवं जातीयाः ये प्रयोगाः वर्तन्ते तत्र विशेषः कश्चन दृश्यते तद् वचन अनाक्रान्तः अस्य विषयस्य प्रयोगः भवति। नाम तानि वचनानि आक्राम्य एषः नियमः न विहितः वर्तते। एवं खलु। प्रयोगं लक्ष्यीकृत्य एव नाम सामान्येन इदं वचनम् उकारान्तः पुंसि भवन्ति परन्तु सर्वत्र न इदं भवति इति भावः। उक्तञ्च लिङ्गविशेषविधिर्व्यापी विशेषैर्यद्बाधित इति एवमन्यत्रापि न केभ्यश्चित् नियमेभ्यः अबाधितस्य लिङ्गविशेषस्य एव विधिः सर्वत्र प्रवर्तते इति भावः। विशिष्टः लिङ्गः यः विशेषे कस्मिंश्चित् लिङ्गे प्रवर्तते तत् सूत्रं तत्र तस्य प्रवृत्तिः प्रदर्श्यते क्रियते परन्तु स्थलान्तरे यदि प्रयोगः लिङ्गान्तरे अर्थभेदवशात् वा अथवा तत्र शिष्टप्रयोगवशात् वा लिङ्गान्तरे अथवा लोकप्रयोगवशात् वा लिङ्गान्तरे यदि दृश्यमानाः सन्ति तर्हि तत्र नूनमेव लिङ्गान्तरग्रहणं कर्तव्यं भवति इति। एवमन्यत्रापि सर्वत्र अवगन्तव्यम् इति भावः। व्याख्याता किं कथयति लिङ्गशेषविधिरिति इति मूले यद् अधुनैव वचनं पठितं खलु तत्र कथयति लिङ्गस्य शेषः अवशेषः तस्य विधिः व्यापी लिङ्गविशेषविधिर्व्यापी काण्डत्रयस्य विधिव्यापी अत्र काण्डत्रये विभक्तमस्ति खलु लिङ्गानुशासनं काण्डत्रयस्य व्यापकः यदि विशेषशास्त्रेण बाधितः न स्यात् इत्यर्थः। एवं खलु। अन्ततः आहत्य अत्र अभिप्रायः स एव नाम अत्र विधयः ये उक्ताः वर्तन्ते ते विशिष्टलिङ्गेषु शब्देषु एते न प्रवर्तन्ते इति भावः। अतः प्रकारान्तरेणापि लिङ्गबोधः तु अस्माभिः कर्तव्यः एव भवति इति। सम्यक्। इति अत्रत्यः भवति अयं कश्चन विशेषः। व्याख्याता अग्रे किं कथयति नपुंसके चेति अस्तु यदा आगमिष्यति इदं वचनं क्वापि तत्रैव द्रक्ष्यामः। अग्रे उच्यते अग्रिमं सूत्रं पठामः।
किं कथयति? धेनुरज्जुकुहुसरयुतनुरेणुप्रियङ्गवः स्त्रियाम् इति भवति अग्रिमं सूत्रम्। अत्र धेनु रज्जु कुहु सरयु तनु रेणु प्रियङ्गु एतेषां शब्दानां समाहारः भवति। स्त्रियाम् एते तत्र स्त्रीलिङ्गे सन्ति, नाम उकारान्तः, सर्वेपि उकारान्ताः उकारान्तः इत्यनेन सूत्रेण पुल्लिङ्गतां प्राप्ताः, परन्तु प्रकृतसूत्रेण स्त्रीलिङ्गता भवति इति भावः। सम्यक्। अतः इयं धेनुः, इयं रज्जुः, इयं कुहुः, अमावास्या या रात्रिः भवति तस्य नाम कुहुः, इयं सरयुः नदीविशेषः, इयं तनुः, इयं रेणुः, इयं प्रियङ्गुः, प्रियङ्गुः कश्चन लताविशेषः, एवं खलु इति अस्ति। अत्र मूले व्याख्यायां वा यः कोऽपि तत्र व्याख्यानपरतया उदाहरणपरतया वा वचनं न दृश्यते, यतः सूत्रे एव सूत्रार्थाः उदाहरणानि च सन्निहितानि वर्तन्ते। सम्यक्। ततः अग्रिमं सूत्रं पश्यामः। समासे रज्जुः पुंसि च इति। समासे सप्तम्यन्तं वर्तते, रज्जुः इति प्रथमान्तं वर्तते, पुंसि इति सप्तम्यन्तं वर्तते, च इति अव्ययपदं भवति। उकारान्तः इत्यनुवर्तते, स्त्रियाम् इत्यनुवर्तते, स्त्री धेनुरज्जु इत्यतः स्त्रियाम् इति अनुवर्तते, लिङ्गम् इत्यस्य अधिकारः तु अस्ति एव। कः सूत्रस्य अर्थः इति चेत् तत्र समासे, समासः कः वयं जानीमः, अन्ते यदि अयं रज्जुशब्दः भवति तर्हि उकारान्तः अयं रज्जुशब्दः समासस्य अन्ते विद्यमानः पुल्लिङ्गतामपि भजते स्त्रीलिङ्गतामपि भजते इति। कर्कटरज्ज्वा कर्कटरज्जुना इति भेदः अवगतः खलु। कर्कटस्य रज्जुः इति वा वक्तुं शक्यते, अथवा विग्रह एवं कर्तुं शक्यते, अथवा समासान्तरं यथा युक्ति द्रष्टव्यम्। अपि च समासे रज्जुः पुंसि च इत्यनेन यदा विकल्पेन लिङ्गव्यवस्था कृता तदा तदेव पुल्लिङ्गे तावत् टा इत्येतस्य नाभावः भवति आङ्ना स्त्रियाम् इत्यनेन, स्त्रीलिङ्गे तन्न भवति। अतः पुल्लिङ्गे तावत् तत्र गुरुणा हरिणा इत्यादिवत् कर्कटरज्जुना इति भवति, स्त्रीलिङ्गे तु कर्कटरज्ज्वा इति च तत्र भवति इति भावः। सम्यक्। अग्रिमं सूत्रम् अधुना पठामः। अग्रे सूत्रं भवति, व्याख्यात्र अत्र चिन्तनं नाम एतत् सूत्रमादाय न किमपि उच्यमानमस्ति, पश्यामः। मूले श्मश्रुजानुवसुस्वाद्वश्रुजतुत्रपुतालूनि नपुंसके इति भवति सूत्रम्। एवञ्च प्रकृते श्मश्रु जानु वसु स्वादु अश्रु जतु त्रपु तालु एतेषाम् इतरेतरयोगद्वन्द्वः भवति नपुंसके। एते शब्दाः नपुंसकलिङ्गे भवन्ति। उकारान्तः इत्यस्य अपवादः अयमपि वर्तते, लिङ्गम् इति अनुवर्तते। सम्यक्। अत्र तदेव इदं श्मश्रु, इदं जानु, इदं वसु, इदं स्वादु, इदम् अश्रु, इदं जतु, इदं त्रपु, इदं तालु, एवम् उदाहरणानि भवन्ति। सम्यक्। व्याख्यातारं पश्यन्तु। मम पुस्तके तत्र किं जातमस्ति, नपुंसके चेति चात् पुंसि इति प्रायः मद्गु मधु इति सूत्रम् अस्ति खलु, तस्य विषये कथयन्नस्ति। परन्तु ततः अग्रे किं कथयन्नस्ति, वसुचार्थवाची तत्तु सूत्रं ततः पूर्वं वर्तते। अतः वसुचार्थवाची इति आदौ पठामः। अत्र पाठभेदं पश्यामि चेत् तदेव पाठभेदः दृष्टश्चेत् तत्रापि एवमेव दृश्यते। अस्तु। ततः वसुचार्थवाची इत्येव आदौ पठामः। अस्तु, अस्ति खलु सूत्रं वसुचार्थवाची इति। सम्यक्।
वसु इति प्रथमाविभक्तेः एकवचनान्तं भवति। च इति अव्ययं भवति। अर्थवाची इति प्रथमाविभक्तेः एकवचनं भवति। नपुंसके लिङ्गम् इति अनुवर्तते। एवं खलु व्याख्याता कथयति अर्थवाची वसुशब्दः नपुंसके च द्रष्टव्यः इति। सम्यक्। अतः तत्र अयं वसुः इदं वसुः इति उभयथा प्रयोगः भवितुमर्हति खलु। मूले कथ्यते अर्थवाची इति किं वसुर्मयूखाग्निधनाधिपेषु एवं खलु। नाम तत्र मयूखार्थे अपि भवति, अग्न्यर्थे अपि भवति, धनार्थे अपि भवति, अधिपार्थे अपि भवति अयं शब्दः। सम्यक्। अतः अयं तु एते अर्थाः तु तत्र अर्थवाचकत्वं न भजन्ते इति कृत्वा प्रकृते वसुशब्दः पुल्लिङ्गे एव भवति इति भावः। सम्यक्। इति अस्ति विशेषः अस्मिन् सूत्रे। इदानीम् अग्रिमं सूत्रम् अत्र पश्यामः। तत्रैव प्रायः व्याख्याता ततः पूर्वम् उक्तवान् किं नपुंसके चेति चात्पुंसि इति। यतः चात्पुंसि अस्मिन् सूत्रे एव आगच्छदस्ति मूले। सूत्रं पठामः। मद्गु मधु सीधु शीधु सानु कमण्डलूनि नपुंसके च इति भवति। सम्यक्। अत्र कथयति नपुंसके चेति चात्पुंसि इति व्याख्याता यत् पूर्वम् उक्तं खलु मूले चात्पुंसि अयं मद्गुः इयं मद्गुः। सम्यक्। तर्हि तत्र नपुंसके अपि च पुल्लिङ्गे एव। सम्यक्। अतः अयं मद्गुः इयं मद्गु इति मद्गूनि एवम् अवगन्तव्यानि अत्र उदाहरणानि। सम्यक्। तर्हि अयं मधुः इदं मधुः अयं सीधुः इदं सीधुः अयं शीधुः इदं शीधुः अयं सानुः इदं सानु। पूर्वं मया उभयत्र शीधुः शीधुः इत्युक्तं खलु। अयं शीधुः इदं शीधुः अयं सानुः इदं सानु अयं कमण्डलुः इदं कमण्डलु। एवम् उदाहरणानि द्रष्टव्यानि। अग्रिमं सूत्रं पश्यामः। तत्र मूले व्याख्यायां च सूत्रं दृश्यते ऋत्वन्तः इति। तत्र ऋत्वन्तः इति प्रथमाविभक्तेः एकवचनान्तं भवति। तत्र ऋश्च तुश्च ऋतु अन्ते यस्य सः ऋत्वन्तः पुमान् इति अनुवर्तते। लिङ्गम् इति च पदम् अत्र अनुवर्तते। सम्यक्। ततः प्रकृते उदाहरणद्वयमुच्यते। मेरुः सेतुः इति। मेरुशब्दः रु अस्य अन्ते अस्ति, सेतुः इत्यत्र तु अन्ते अस्ति, अतः अस्य पुल्लिङ्गता भवति। प्रक्षेपणे इति धातोः रुप्रत्यये सति मीपीभ्यां रुः इति औणादिकं सूत्रं चतुर्थे पादे भवति। तस्मात् तेन अत्र रुप्रत्ययः भवति। सेतुः इत्यत्र सिंहबन्धने इति धातोः सीतनिकमित्यादि औणादिसूत्रेण तुन् इति प्रत्ययः भवति। ऋत्वन्तः इत्यनेन पुल्लिङ्गता च भवति। उदाहरणस्यापि पुल्लिङ्गता भवति इति भावः। व्याख्याता कथयति उकारो नकारेत्संज्ञकः। नाम प्रकृते रु इत्यत्र तु इत्यत्र च इकार उपदेशे जननासिकेत् इत्यनेन सूत्रे इत्यनेन अनयोः इति संज्ञा न भवति। सम्यक्। मेरुः सेतुरित्यत्र सितनिगमि मसि सच्च विधाय कुशिभ्यस्तुनिति तुन् खलु। सूर्यवाचकः प्रथमशब्दः अत्र सूर्यवाचको भवति इति विशेषः। सम्यक्। अग्रिमसूत्रं प्रति व्याख्याता इङ्गितं करोति दारुकशेरु।
मूले पश्यामश्चेत् सूत्रं भवति दारुकशेरुजतुवस्तुमस्तूनि नपुंसके इति अस्ति। तर्हि तत्र आम् दारु कशेरु जतु वस्तु मस्तु एतेषां शब्दानां तत्र इतरेतरयोगद्वन्द्वः भवति। एते नपुंसकलिङ्गे भवन्ति। इदं दारु, इदं कशेरु, इदं जतु, इदं वस्तु, इदं मस्तु, एवं रीत्या अवगन्तव्यम्। एतेषां शब्दानाम् अर्थज्ञानाय कोशाः अपि द्रष्टव्याः। पर्यायशब्दानादाय ज्ञातुं शक्नुमः। दारु अर्थात् काष्ठविशेषः खलु। कशेरुः अर्थात् जीवातुः, बेक् बोन् इति वदामः खलु। जतुः, जतु इति कशेरु जीवातुः, जतु लाक्षा वस्तु कश्चन पदार्थविशेषः, मस्तु इति दध्नः तत्र अम्लीयं जलम् अथवा अम्लीयः जलविशेषः भवति। सम्यक्। ऋत्वन्तः इति पुंस्त्वस्यापवादः इति। दारु कशेरु जतु इति एते तु त्वन्ताः दारु कशेरु इति ऋवन्तः न रु अन्ते वर्तते अनयोः। जतु वस्तु मस्तु इति त्वन्ताः वर्तन्ते। अतः प्राक्तनसूत्रेण ऋत्वन्तः इत्यनेन पुंस्ता प्राप्ता, एतेन नपुंसकलिङ्गता विधीयते इति भावः। व्याख्याता कथयति जत्वादित्वा दृप्रत्ययान्ताः एते। औणादिकीं व्यवस्थां कथयन्नस्ति। कंसञ्चाप्राणिनी कुत्र आगतमिदम्? अस्तु, कंसञ्चाप्राणिनी इति सूत्रम् अथवा इदं वचनं यत्र आगमिष्यति तत्र पश्यामः। मूले तावत् अग्रिमं सूत्रं वयम् अधुना पठामः। तत्र सक्तुर्नपुंसके च इति अस्ति अग्रिमं सूत्रं। सक्तुः प्रथमाविभक्तेः एकवचनान्तं पदं भवति। नपुंसके इति सप्तम्यन्तं च इति अव्ययपदं। सम्यक्। अग्रे उक्तं चात् पुंसि नाम चकारात् पुंसि अपि अयं शब्दः भवति इति। अतः अयं सक्तुः, इदं सक्तु इति उभयतः अपि भवति। शचसमवाये इति धातोः तुन् प्रत्ययः औणादिकः भवति। सक्तु इति शब्दे खाद्य पिष्टविशेषः। सम्यक्। अग्रे सूत्रं वर्तते प्राग्रश्मेरकारान्तः। पुनः वदामि प्राग्रश्मेरकारान्तः इति अधिकारसूत्रं भवति। तत्र प्राक् इति अव्ययपदं भवति। रश्मेः इति पञ्चमी विभक्तेः एकवचनान्तं भवति। अकारान्तः इति प्रथमाविभक्तेः एकवचनान्तं भवति। मूले उक्तवान् खलु रश्मिदिवसाभिधानानि इति वक्ष्यति इति सूत्रमग्रे वक्ष्यते। ततः प्राग् एतस्माद् अकारान्तित्यधिक्रियते। अकारान्तः इत्यस्य तत्र अधिकारो भवति इति भावः। सम्यक्। अग्रिमं सूत्रं पठामः। कोपधः। सम्यक्। कः उपधा यस्य सः कोपधः। कः नाम क इति वर्णः विवक्षितः वर्तते। ततः प्रकृते प्राग्रश्मेरकारान्तः इत्यतः अकारान्तः इत्यनु वर्तते। पुमान् लिङ्गम् इति एतदधिकारद्वयं तु अत्र लभ्यते एव। सम्यक्। ततः सूत्रस्य अर्थः द्रष्टव्यः। मूले एव उक्तः अस्ति कोपधः अकारान्तः पुंसि स्यात्। अकारान्तः तस्य उपधावर्णः च ककारः अपेक्षितः, तादृशशब्दः पुंसि भवति इति भावः। स्तबकः कल्कः इत्यस्ति। स्थस्तोम्बजबकौ इत्यनेन अबकप्रत्ययः भवति। क्व स्तबकः इत्यत्र स्था धातोः तद् भवति। औणादिकी अत्र व्यवस्था भवति। धातुः स्था, प्रकृतिः अबक, स्तबक इति सिद्ध्यति। धातोः आकारलोपः भवति।
अयं शब्दः कोपदः अस्ति, अकारान्तोऽपि वर्तते, अतः कोपदः इत्यनेन सूत्रेण पुल्लिङ्गता भवति। कल्कः कलशब्दसङ्ख्यानयोः इत्यनेन कृताधारार्चिकलिभ्यः कः इति औणादिकसूत्रेण कप् प्रत्ययः भवति। कल्का एवं खलु। अस्यापि कोपधत्वं वर्तते, अकारान्तत्वं च वर्तते इति कृत्वा पुंलिङ्गता अत्र ज्ञेया। सम्यक् इत्यस्ति। समीचीनम् इति विशेषेण। यदि तु यथा कारकपाठक इत्यादयः शब्दाः वर्तन्ते खलु, तेपि अकारान्तः कोपधाश्च, परन्तु तेषु अयं नियमः न प्रवर्तते। ते विशेष्यनिघ्नाः भवन्ति। स्वयं विशेष्यभूताः ये सन्ति शब्दाः, स्तबकः, कल्कः इत्यादयः, तेषामेव अत्र पुल्लिङ्गता ज्ञेया इति भावः। सम्यक् इति अयं विशेषः अस्मिन् सूत्रे। अग्रिमं सूत्रं पश्यामः। प्रातिपदिकांशुकोल्मुखानि नपुंसके। पुनः पठामि। चिबुकशालूकप्रातिपदिकांशुकोल्मुखानि नपुंसके इति भवति सूत्रं। तर्हि चिबुक, शालूक, प्रातिपदिक, अंशुक, उल्मुख एते अकारान्ताः कोपधाश्च शब्दाः नपुंसकलिङ्गे भवन्ति। उक्तं मूले पूर्वसूत्रापवादः। सम्यक्। पूर्वसूत्रस्य अयमपवादो भवति इति। एवं खलु। अन्यथा तत्र प्रकृते नाम पुल्लिङ्गतैव स्यात् इति भावः एतेषामपि शब्दानाम्। एवं खलु। तर्हि इदं चिबुकम् इति वक्तव्यं। चीबृ आदानसंवरणम् इति धातोः औणादिके कुप्रत्यये सति मृगय्यवादिभ्यश्च इत्यनेन कुप्रत्यये सति चिबुक इति शब्दः सिद्ध्यति। शालूक शल चलनसंवरणयोः इति धातोः शलिमण्डी इत्यादिसूत्रद्वारा ऊकणप्रत्ययः भवति। शालूक इति सिद्ध्यति। प्रातिपदिकम् एवं खलु। प्रतिपदं भवं प्रातिपदिकं तु अस्माकं व्याकरणशास्त्रे प्रसिद्धं भवति। अतः इदम् अयं शब्दः पुनः अंशुकम् इति। अंशु इति उपपदात् कै शब्दे इति धातोः आतोनुसर्गे कः इति कप्रत्ययः सति अंशुकशब्दः सिद्ध्यति। सः उल्मुखम् उषदाहे इत्यनेन उल्मुखदर्विहोमिनः इति औणादिसूत्रेण मुखप्रत्यये सति शब्दः अयं सिद्ध्यति। अतः एते सर्वे शब्दाः ये सन्ति तेषां चिबुकेत्यादिसूत्रद्वारा नपुंसकलिङ्गता भवति। कोपदः इत्यनेन पुंलिङ्गता न भवति इति भावः। सम्यक् इति अस्त्यत्र विशेषः। ततः अग्रिमं सूत्रम् अधुना वयं पठिष्यामः। अग्रे सुदीर्घं सूत्रं भवति, तत् पठामः। तत्र कण्टकानीकसरकमोदकचषक मस्तकपुस्तक तडाकनिष्कशुष्कवर्चस्कपिनाकभाण्डकपिण्डक खलु। कटक षण्डक कपिटक तालक फलक पुलाकानि नपुंसके च। सम्यक्। तर्हि एतानि पुल्लिङ्गे अपि भवन्ति, नपुंसकलिङ्गे अपि भवन्ति इति भावः। कानि कानि सन्ति एकवारं पठामि पुनः। कण्टक अनीक, कण्टक अनीक इत्येव उक्तं खलु। कण्टक अनीक सरक मोदक चषक मस्तक पुस्तक तडाक निष्क शुष्क वर्चस्क पिनाक भाण्ड पिण्डक कटक षण्डक पिटक तालक फलक पुलाक एते शब्दाः पुल्लिङ्गे अपि भवन्ति, नपुंसकलिङ्गे अपि भवन्ति इति भावः। मूले किं कथयति? चात् पुंसि। आम् अस्तु। अयं कण्टकः, इदं कण्टकम् इत्यादि एवं रीत्या उच्यते। सम्यक्। तर्हि कण्टकः कटिधातोः णुल्दृचौ इति णुल् प्रत्यये सति अयं शब्दः सिद्धः भवति। अनीकः
अन प्राणनेति धातोः आणादिके ईकन् प्रत्यये सति अनेकशब्दः सिद्धः भवति। सरकः तत्र सृ गतौ इति धातोः उन् प्रत्यये सति औणादिके उन् प्रत्यये क्रियादिभ्यां संज्ञायाम् उन् इत्यनेन उन् प्रत्यये सति सरकः इति शब्दः सिद्धः भवति। ततश्च मोदकः मुदहर्ष इति धातोः तत्र णुल् प्रत्यये सति मोदकः इति सिद्धः भवति शब्दः। चषकः चषभक्षणे इति धातोः तत्र णुल् प्रत्यये सति अयं शब्दः सिद्धः भवति। मस्तकः मसी परिमाणे इति धातोः इषिभ्यां तकन् इति औणादिकत्तकनि तकन् प्रत्यये सति अयं शब्दः सिद्धः भवति। पुस्तकशब्दः तत्र पुस्त इति शब्दात् स्वार्थे कन् प्रत्यये सति पुस्तकशब्दः सिद्धः भवति। ततः तडाकः तडताडने इति धातोः पिनाकादेश्चितेन आकप्रत्यये सति तडाकशब्दः सिद्धः भवति। ततः निष्कः अयं तु निपूर्वकात् षड्लु इति धातोः नौ सदेर्डिच्चा इत्यनेन कनि सति शब्दः सिद्धः भवति। शुष्कः शुषधातोः कक् प्रत्यये सति शुष्कशब्दः सिद्धः भवति। वर्चस्कः तत्र वर्चदीप्तौ इति धातोः असुन् प्रत्यये सति ततः कुत्सायाङ्कन् इति कनि सति वर्चस्क इति शब्दः सिद्धः भवति। पिनाकः पाधातोः पिनाकादयश्चित्तेन आकप्रत्ययान्ततया अयं शब्दः सिद्धः निपात्यते। भाण्डकः भणशब्दे इति धातोः यमन्ताड्डः इत्यनेन डप् प्रत्ययादिकं कृत्वा प्रज्ञादिभ्यश्चति स्वार्थे अणादिकं कृत्वा अयं शब्दः सिद्धः भवति। पिण्डकः पिडिसङ्गहते इति धातोः पचाद्यच प्रत्ययद्वारा पिण्डकः ततः स्वार्थे कर्न् प्रत्यये पिण्डकः इति सिद्धः भवति। कटके शब्दः कटे वर्षा प्रवणयोः सूत्रात् सूत्रद्वारा कृण्यादिभ्यः संज्ञायाम् उन् इत्यनेन उन् प्रत्यये सति अयं शब्दः सिद्धः भवति। षण्डक इति शब्दः षडिरुजायां सङ्घाते च इत्यनेन नुल् प्रत्यये सति सिद्धः भवति। पिटकः पिटशब्दसङ्ख्यानयोः इति धातोः क्विनि अयं शब्दः सिद्धः भवति। तालकः अयं तलप्रतिष्ठाकरणयोः इति सूत्रद्वारा नुल् प्रत्यये सति शब्दः सिद्धः भवति। फलकः ञफलविसरणे इति धातोः क्रियादिभ्यसंज्ञायाम् उन् इति उन् प्रत्यये सति अयं शब्दः सिद्धः भवति। पुलाकः पुलमहत्त्वे इति धातोः बलाकादयश्चित्तेन सूत्रेण आकप्रत्ययान्तः अयं शब्दः साध्यते। सम्यक् एवञ्च एतावन्तः शब्दाः प्रकृते ये वर्तन्ते तेषां सर्वेषामपि कण्टकानीकित्यादिसूत्रद्वारा विकल्पेन तत्र लिङ्गव्यवस्था नाम पुल्लिङ्गता अपि भवति नपुंसकलिङ्गता अपि भवति इति अत्र भवति विशेषः। सम्यक् अग्रिमं सूत्रम् अधुना वयं पठामः। तत्र मूले पश्यामश्चेत् सूत्रम् अस्ति टोपधः इति खलु। तत्र टः उपधा यस्य सः टोपधः इति वक्तव्यं। प्रथमाविभक्तेः एकवचनान्तमिदं भवति। पुमान् इति अत्र अनुवर्तते, लिङ्गम् इति च अनुवर्तते, अपि च तत्र प्राग्रश्मे रकारान्तः इत्यतः तत्र अकारान्तः इति च अनुवर्तते। सम्यक् ततः सूत्रार्थः द्रष्टव्यः। मूले यः उक्तः टोपधोकारान्तः पुंसि च टः अकारान्तशब्दः परन्तु तस्य टकारः उपधायाम् अपेक्षितः सः पुंसि च इति न पुंसि स्यात् इति नाम पुल्लिङ्गे भवति इति। घटः पटः घटचेष्टायाम् इति धातोः पचाद्यचि घटशब्दः सिद्ध्यति। पटः पटविस्तारितधातोः पचाद्यचि पटशब्दः सिद्धः भवति। शब्दद्वयमपि अकारान्ततां भजते किञ्च टोपधत्वं भजते। अतः
प्रकृते घटः पटः इति लिङ्गव्यवस्था ज्ञेया। अत्रापि अपवादाः सन्ति, ते उच्यन्ते। सूत्रं मूले द्रष्टव्यमग्रिमम्। किरीटमुकुटललाटवटवीटशृङ्गाटकराटलोष्टानि नपुंसके इति अस्ति सूत्रं। तत्र किरीट नाम अत्र प्रथमे पदे इतरेतरयोगद्वन्द्वः भवति। किरीटमुकुटललाटवटवीटशृङ्गाटकराटलोष्ट एते शब्दाः तत्र नपुंसकलिङ्गे भवन्ति। टोपदः इत्यस्य अयम् अपवादः। किरीटमित्यादि इति उक्तं तत्र मूले सम्यक्। तत्र क्रूविक्षेपे इति धातोः क्रूतृकिपिभ्यः कीटन् इति कीटन् प्रत्यये सति किरीट इति सिद्ध्यति। मुकुटमिति मकिमण्डन इति धातोः औणादिके उट् इति प्रत्यये नाम बाहुलकात् उट् प्रत्यये मुकुट इति शब्दः सिद्धः भवति। ललं विलसति अटति ललम् अटति इति ललपूर्वकत्वात् अटधातोः बाहुलकात् आट च प्रत्यये सति ललाट इति शब्दः सिद्धः भवति। वटम् इति तत्र वटवेष्टने वा अथवा कश्चन धातुः द्रष्टव्यः, ततः औणादिकप्रत्ययो वा अथवा पचाद्य च वा विधेयः, ततः वट् इति शब्दः सिद्धः भवति। वीट इति अयमपि शब्दः वटधातोः औणादिकप्रत्यये अथवा बाहुलकात् साधनीयः। शृङ्गाट इति अत्रापि तत्र शृङ्ग इति उपपदपूर्वकत्वात् अटधातोः कर्मण्यण इत्यनेन शृङ्गाट इति शब्दः सिद्धः भवति। कराट इति तत्र बाहुलकात् आट च प्रत्यये सति क्रूधातोः कराट इति। लोष्ट इति लोष्टसङ्घात इति धातोः पचाद्यचि सति लोष्टशब्दः सिद्धः भवति। सर्वत्रापि येषु शब्देषु पुल्लिङ्गताया प्राप्ता, येषां शब्दानां पुल्लिङ्गताया प्राप्ता भवति, सा प्रकृते न भवति, प्रकृते नपुंसकलिङ्गत्वमेव भवति इति भावः। सम्यक्। ततः अग्रिमं सूत्रम् अधुना वयं पठामः। तत्र अग्रे सूत्रं भवति कुटकूट कपटकवाट कर्पट नट निकट कीट कटानि नपुंसके च। सम्यक्। इति प्रथमे पदे अत्र कुट कूट कपट कवाट कर्पट नट निकट कीट कट एतेषां शब्दानां समाहारद्वन्द्वः भवति। नपुंसके इति सप्तम्यन्तं च इति अव्ययपदं भवति। पुमान् इति लिङ्गमिति च अधिकारद्वयमत्र लभ्यते। टोपधः इति अपि अनुवर्तते। अपि च प्राग्रश्मेरकारान्तः इत्यतः अकारान्तः इति च अनुवर्तते। सम्यक्। चात् पुंसि कुटः कुटम् इत्यादि अयं कुटः इदं कुटम् इति इमानि अत्र उदाहरणानि अवगन्तव्यानि। तत्र कुटधातोः औणादिक्या व्यवस्थया अथवा प्रकारान्तरेण वा एतत् शब्दद्वयं साधनीयम्। एवमेव कपट इति कवाट इति कपट इत्यत्र कस्य पटः कपटः ब्रह्मणोऽपि पटः व्यापकनाम व्युत्पत्तिः अत्र दर्श्यते। कोशादिकम् अथवा कोशव्याख्यानानि द्रष्टव्यानि। अस्माभिः लिङ्गनिर्णयः अत्र प्राधान्येन क्रियमाणः वर्तते। सम्यक्। एवमस्ति। ततः कवाटः इति अस्ति। कवाटः कवाट इत्यत्र कं वातं शिरः वा वटति वटवेष्टन इति धातोः तत्र पचाद्यचि अयं शब्दः साध्यते। कवाटः वातम् अटति इति खलु। कं वातम् अटति इत्युक्तं खलु। ततः कर्पट इति शब्दः साध्यते। क्रूधातोः विचि सति कर् इति शब्दः सिद्धः भवति। ततः कर्चासौ पटश्च कर्पट इति साध्यते। नट इति एवं खलु। णं धातोः नाम नम् इति भवति। औणादिकः डटप्रत्ययः जनिदाच्यु इत्यादि सूत्रद्वारा अयं शब्दः सिद्धः भवति।
ततः निकट इति शब्दः निपूर्वकात् कटे इति धातोः पचाद्यचति निकटशब्दः सिद्धः भवति। ततः कीटशब्दः कटशब्दश्च कटे वर्षावरणे मतिनेन कटशब्दः च सिद्धः भवति। कीट् इत्यदापि कट् धातोः किमपि काचित् औणादिकी व्यवस्था एव तत्र द्रष्टव्या भवेत्। एवञ्च एते सर्वेपि सूत्रे शब्दाः ये पठिताः वर्तन्ते ते नपुंसकलिङ्गे अपि भवन्ति, पुंलिङ्गे अपि भवन्ति, नपुंसकलिङ्गे अपि भवन्त्येव इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रिमं णोपदः इति सूत्रमादाय वयम् अग्रिमे पाठे उपस्थिताः भविष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयते तराम्। एवञ्च लिङ्गानुशासनप्रकरणस्यास्य अस्माकं क्रमे एषः तत्र चतुर्थः पाठः सम्पन्नतां गतः। पुल्लिङ्गाधिकारस्य तु तावत् द्वितीयः एवञ्च अत्रैव पाठः उपसंह्रियते। अग्रिमे पाठे पुनः मिलामः। नमः सर्वेभ्यः श्रोतृभ्यः।